नमस्कारः। संस्कृत ज्ञान गंगायाम् आसक्तिवन्तः सहृदयाः प्रियदर्शकाः अभिवादनम्। वार्तावल्याः लोकप्रियता सातत्येन वर्धमाना लक्ष्यते। संजयोऽहम्। अहमस्मि ऋचा। संजय, लोकप्रियतां मेनाम् एवमेव सन्धारयितुं किमस्ति अद्यतनाङ्कस्य वृत्तविशेषम्? अद्य तु गणित विशारदेन प्रोफेसर मंजुल भार्गवेन सह संवादः। सततगाः शार्दूल विक्रीडितम्। संस्कृत क्षेत्रीयाः घटनाक्रमः। गीतानुवाद स्पर्धायाः निर्णय घोषणं च वार्तावल्याः वैशिष्ट्यानि। संजय, अपि जानासि कस्यचिदपि कार्यक्रमस्य साफल्याय ज्येष्ठजनानाम् आशीर्वादः महत्वाधायिनः। वार्तावल्याः साफल्याय अपि सूत्रमिदं संस्मरणीयम्। उचितं कथयसि। तर्हि पश्यात्र सुभाषितमपि तवोक्तिमेव प्रतिपादयति। अभिवादनशीलस्य नित्यं वृद्धोपसेविनः चत्वारि तस्य वर्धन्ते आयुर्विद्याय शोबलम्। नित्य प्रतिदिन बड़ों को प्रणाम करने वाले और उनकी सेवा करने वाले व्यक्ति की आयु, विद्या, यश और बल, इन 4 गुणों की वृद्धि होती है। Those who respect the elders and serve them gain by enhancement of 4 virtues: longevity, knowledge, fame and strength. नूनं सुभाषिते उदाहृताः 4 गुणाः उत्तममानवजीवनाय उपयोगिनः सन्ति। तत्र विद्यार्जनं तु वयसः कस्मिंश्चिदपि चरणे स्वीकार्यं स्यात्। विविध वैश्विकवृत्तानां ज्ञानार्जनम् अस्मिन्नेव समाविशति। तदेव चास्ति हेतुः प्रवाहि वार्ताक्रमस्य। प्रधानमंत्री नरेंद्र मोदी पठानकोट आतंक्याक्रमणाय उत्तरदायिनः जनान् गुल्मान् च विरुध्य पाकिस्तानेन शीघ्रमेव कठोरव्यवहारस्य आवश्यकतां सबलं प्रत्यपादयत्। विषयेऽस्मिन् पाकिस्तान प्रधानमन्त्री नवाज शरीफः दूरभाषेण श्रीमोदिनं सम्भाष्य आतंकवादिनः विरुध्य शीघ्रमेव व्यवहर्तुं समाश्वासयत्। देशस्य पूर्वोत्तरराज्येषु दुरापन्नेन भूकम्पेन प्रायः 7 जनाः मृताः, भूयोऽपि 100 जनाः आहताः अभूवन्। भूकम्पस्य केन्द्रं मणिपुरस्य तमिङ्ग्लोङ्गस्थले अवर्तत। दिल्ल्यां 24 विश्वपुस्तकमेलकं समारब्धम्। 9 दिवसात्मके मेलकेऽस्मिन् भूयोऽपि सहस्रं प्रकाशकाः भागं गृह्णन्ति। जम्मूकश्मीर मुख्यमन्त्री मुफ्ती मोहम्मद सईदः दिवङ्गतः। तस्य निधनम् अभिलक्ष्य जम्मूकश्मीरे 7 दिनात्मकः शोकः घोषितः। मुम्बय्यां विद्यालयीय क्रिकेट क्रीडायां प्रतिदिनं नूतनं विश्वकीर्तिमानं विरच्यते। क्रिकेट क्रीडकेन प्रणवेन 9,100 धावनाङ्कान् समर्ज्य इतिहासः विरचितः। उत्तर कोरिया देशेन हाइड्रोजन विस्फोटास्त्रस्य परीक्षणं विहितम्। जापानेन अन्य प्रतिवेशि देशैश्च विषयेऽस्मिन् चिन्ता प्रकटिता। सऊदी अरब देशे धर्मगुरोः पाशनस्य अनन्तरं सऊदी अरब ईरान देशयोर्मध्ये सम्बन्धः आततिपूर्णः जातोऽस्ति। सऊदी अरबेन ईरानेन सह कूटनीतिकसम्बन्धः विच्छिद्दीकृतः। कालीकट विश्वविद्यालयस्य संस्कृत विभागेन अस्य मासस्य 7 दिनाङ्के शिलालेखसाहित्यस्य दशा इति विषये अन्ताराष्ट्रियगोष्ठी एका समायोजिता। पोलेण्ड् देशस्य सुख्यात संस्कृत विदुष्या प्रोफेसर लीदिया सुदीखा वर्यया सुख्यात संस्कृत विदुषा प्रोफेसर सी राजेन्द्र वर्येण च शोधपत्राणि प्रस्तुतानि। अवसरेऽस्मिन् सर्वसमृद्धि इति पाणिनीय व्याकरणाधृतं पुस्तकं विमोचितम्। बड़ौदा नगरस्य महाराजा सयाजीराव विश्वविद्यालयस्य ओरिएण्टल इन्स्टिट्यूट संस्थाने विगतमासे 28 दिवसे नेशनल मिशन फॉर मेनुस्क्रिप्ट इत्यस्य सहयोगेन तत्त्वबोधव्याख्यानं समायोजितम्। अवसरेऽस्मिन् गण्यमान्यैः जनैः व्याख्यानं व्याहृतम्। संजय, अस्मदीयाः प्रवाहि वार्ताः संस्कृतजगतः वृत्तजातं विना अपूर्णाः इव लक्ष्यन्ते। आम्, तत्र तु संस्कृतवृत्तम् अस्त्येव, तद् अतिरिच्यापि वर्तते। किमस्ति तत्? अपि श्रुतं त्वया रत्नावली नाटकविषये? महाकविना श्रीहर्ष विरचितेन रत्नावली नाटिका अचिरमेव नवदिल्ल्यां मञ्चिता अस्ति। जानीमः तद्गतमेव वृत्तम्। संस्कृत वाङ्मये मनोरञ्जकं मनोहारी च अस्ति बहु किमपि। तथापि नाट्यम् अतिमधुरम् आह्लादकं च तत्र प्रतिभाति।
इदमेव दृष्टं जवाहरलाल नेहरू विश्वविद्यालये अन्ताराष्ट्रिय वेदांत परिषदः 22 अधिवेशने आयोजितायां संस्कृत नाट्य प्रस्तुत्याम्। अत्र महाकवि श्रीहर्ष विरचिता रत्नावली नाटिका तत्रत्यैः छात्रकुशीलवैः अभिनीता। चतुरङ्क संवलितायाम् अस्यां नाटिकायां श्रीहर्षेण कथावस्तुनः अभिनयाङ्गार्थं विशेषेण अवहितमस्ति। विजय वर्मन अपि जीतः कौशलः देवस्य प्रभावेण जयतु जयतु भवान् जितमस्माभिः। नाटिकायामस्यां नायिकायाः रत्नावल्याः पतिः चक्रवर्ती सम्राट् भविष्यति इति ज्योतिर्विदः वचनं विज्ञाय वत्सराजस्य उदयनस्य अमात्येन यौगन्धरायेण स्वीय बुद्धिचातुर्येण रत्नावली उदयनयोः विवाहः कार्यते। अत्र हि नायिका रत्नावली सागरिका इति प्रच्छन्न नाम्ना उदयने अनुरक्ता आसीत्। तथापि तस्य जनस्य अन्यो दर्शनोपायो नास्ति। तत् यथा तथा आलिख्य एनं प्रेक्षिष्ये। महाकविना श्रीहर्षेण भारतीय नाट्यशास्त्रस्य व्यावहारिकं रूपं नाटिकायां प्रदर्शितमस्ति। सममेव भारतीय नाट्यपरम्परायां सात्विकप्रेम्णः मधुरिम्णः त्यागभावस्य च निदर्शनं मर्मस्पर्शिपद्धत्या प्रतिपादितं। नाट्यप्रस्तुत्या अनया न केवलं लोकमनांसि रञ्जितानि अपितु जनमनस्सु संस्कृतनाट्यशास्त्रस्य परम्परा पुनरपि प्रभावमापादिता, पोषिता, वर्धिता चापि। भुवनमण्डले नवयुगमुदयतु सदा विवेकानन्दमयं सुविवेकमयं स्वानन्दमयम्। सश्रद्धं गीयते अत्र। संजय, कोऽस्ति हेतुः? स्मरामि तं महापुरुषं। विवेकेऽपि यस्य आनन्दः, आनन्देऽपि यस्य विवेकः। मन्ये एषस्तु स्वामी विवेकानन्दः। सम्यक् अवहितम्। अस्य युगपुरुषस्य जीवने मानवता धर्मः सर्वोपरि दृग्गोचरी दृश्यते। अतश्चैव अमुना महात्मना दरिद्रदेवो भव इति मानवतायाः नूतना व्याख्या शिरोधारिता। जनवरी मासीये 12 दिवसे तस्य जयन्तीम् अनुसृत्य तस्मै प्रणतिरूपं प्रस्तूयते विवरणमेकम्। इदमासीत् 18 शताब्दीयं 93तमं वर्षम्। स्थानमासीत् अमेरिकादेशीयं शिकागो नगरम्। आयोजनं च आसीत् विश्वधर्म परिषत्। सिस्टर्स एंड ब्रदर्स ऑफ अमेरिका। स्वामिनो विवेकानन्दस्य प्रारम्भिकैरेव एभिर्वचोभिः अमेरिकावासिनां मनांसि भावाभिभूतानि। एवं चैव भारतीयम् अध्यात्मपरिप्लुतं वेदान्तदर्शनम् अमेरिका यूरोप क्षेत्रीयेषु सकलदेशेषु प्रतिष्ठाम् अगमत्। स्वीयाभिभाषणे स्वामी विवेकानन्दः प्रावोचत्, रुचीनां वैचित्र्याद् ऋजुकुटिलनानापथजुषां नृणाम् एको गम्यः त्वमसि पयसाम् अर्णव इव। अर्थात जैसे नदियां भिन्न भिन्न स्रोतों से निकलकर समुद्र में मिल जाती हैं, उसी प्रकार हे प्रभु अपनी रुचि के अनुसार अलग अलग रास्ते से जाने वाले लोग अंत में तुझ में ही आकर मिल जाते हैं। अस्यामेव धर्म परिषदि स्वामिना विवेकानन्देन श्रीमद्भगवद्गीतायाः उपदेशामृतम् आपायितमासीत्। ये यथा माम प्रपद्यन्ते तांस्तथैव भजाम्यहम् मम वर्तमान वर्तन्ते मनुष्याः पार्थ सर्वशः। अर्थात जो कोई मेरी ओर आता है, चाहे किसी प्रकार से हो, मैं उसको प्राप्त होता हूँ। लोग भिन्न मार्ग द्वारा प्रयत्न करते हुए अंत में मेरी ही ओर आते हैं। विश्वस्मिन् विश्वे भारतीय संस्कृतेः मोहक परिमलम् आतन्वानः स्वामी विवेकानन्दः साहित्येतिहास दर्शनशास्त्राणां प्रकाण्ड पंडितः आसीत्। हिंदू धर्माय प्रगतिशील व्यावहारिक प्रतिष्ठाम् उपपाद्यमानः स्वामी अयं युग प्रवर्तकः आध्यात्मिक गुरुः प्रकीर्त्यते। सामर्थ्यशाली सभ्यतायाः अभिवर्धनार्थं
पाश्चात्य विज्ञानम् ऐहिकवादं च भारतीय आध्यात्मिक संस्कृत्या सह संश्लेषयितुं स्वामिना साग्रहं प्रतिपादितम्। 18 शताब्दीये 63तमे वर्षे जनवरी मासे 12 दिने कोलकातायां लब्धजन्मा नरेन्द्रनाथः युवावस्थायामेव स्वीयगुरोः रामकृष्ण परमहंसस्य साहचर्यम् अध्यगच्छत्। ईश्वरो विद्यते, मानवश्च तम् उपगन्तुम् अर्हति इति विश्वासः परमहंसेन नरेन्द्रनाथे आहितः। विवेकानंद स्वामी संस्कृतभाषां देववाणित्वेन आद्रियते स्म। एकदा तेन प्रतिपादितं यत् संस्कृतशब्दानां ध्वनिरेव केवलं, समं चैव येषाम् उच्चारणं मानवे सम्मान सामर्थ्य परिपोषके वर्तेते। अपरस्मिन् प्रसंगे विवेकानंद स्वामिना उदीरितं संस्कृत भाषा अतीव प्रगल्भा अस्ति, वैदिक संस्कृतं च अति प्राचीनम् अस्ति। संस्कृत भाषायाः वाक्यरचनं सुपरिष्कृतं सत् प्रत्येकमपि शब्दम् अधिकृत्य युगानुयुगं परिचर्चितुं क्षमते। स्वामी विवेकानन्देन रामकृष्ण मिशन इति संस्था बेलूर नगरे च रामकृष्ण मठः संस्थापितौ। गतशताब्दीये द्वितीये वर्षे वयसः 39 एव वर्षे बेलूर मठे ध्यानावस्थायामेव स्वामिना विवेकानन्देन महासमाधिरधिगता। जीवे जीवे शिवस्वरूपं सदा सेवायां भावयति स्म स्वामी विवेकानन्दः। संजय, नाट्यं तु साहित्यशास्त्रस्य अन्यतमः प्रकारः। विविधशास्त्राणां सिद्धान्तान् अवलम्ब्य विदुषां पारस्परिकी परिचर्चा अपि संस्कृतजगति विशेषताम् आवहति। परिचर्चा अर्थात् शास्त्रार्थः। अचिरमेव मैसूरनगरे एतादृशी शास्त्रवाक्यार्थसभा एका सम्पन्ना। किमासीत् तत्र इत्येव प्रस्तूयते वृत्तेऽस्मिन्। वेदशास्त्रस्य समस्तशाखानां परिपोषणाय कर्णाटकराज्यस्थे मैसूरनगरे अवधूतदत्तपीठेन प्रतिवर्षं वेदपारायणानि, शास्त्रप्रवचनानि, विद्वत्सम्माननञ्च सम्पाद्यन्ते। नातिचिरमेव तत्र नवमवार्षिकशास्त्रसभा समनुष्ठिता, यत्र व्याकरण न्याय मीमांसा शास्त्रेषु विविधपरिचर्चाः सम्प्रवृत्ताः। हे बुद्धियमन्त्रं मे गोपाय यमृषयस्त्रैविदा विदुः निजः सामान्ययोगुंषी साहि श्रीरमृता सताम्। अत्र च वैश्वदेवेन यजेत इत्यस्मिन् वाक्ये वैश्वदेवपदं गुणविधिः उत कर्मनामधेयम् इति संशयः। इदं वाक्यं चातुर्मास्य कर्मणः वैश्वदेवपर्वणि विद्यमानानाम् अष्टानां यागानां विधायकानि यानि आग्नेयमष्टाकपालनिर्वपति इत्यादीनि वाक्यानि सन्ति, तदुत्तरं पठितम्। ईदृश्यः शास्त्रार्थसभाः दक्षिणभारते पुरातनीं ऋषिपरम्परां सम्पोषयन्त्यः अद्यापि भारतीयज्ञानधारां संस्कृतज्ञानवारिधिं च सुतरां संरक्षन्ति। वार्ताकक्षीयं विवरणं डीडी न्यूज़। अहो साधु, वृत्तेनामुना वादे वादे जायते तत्त्वबोधः इत्येव तथ्यं प्रमाणितमस्ति। अलं वादेन अपि जानासि गणितशास्त्रमपि संस्कृतोद्भूतम्। गणितं न रोचते मे, नीरसोऽयं विषयः। अयि नास्ति नीरसः। अमेरिकादेशवर्तिना प्रोफेसर मंजुल भार्गवेन गणितशास्त्रस्य संस्कृतसम्पृक्तम् उपयुज्य विषयोऽयं सरलीकृतः। यदि नास्ति विश्वासः तर्हि चक्षुर्वै सत्यम्। फील्ड्स मेडल इति प्रतिष्ठापूर्ण वैश्विक बहुमानेन समलङ्कृतः गणितविशारदः प्रोफेसर मंजुल भार्गवः सद्यकाले अमेरिकादेशे प्रिन्स्टन् विश्वविद्यालये गणितविभागे प्राध्यापकरूपेण नियोगरतः। बाल्यादेव गणिते प्रगाढरुचिमादधानेन अमुना संस्कृतम् उपयुज्य
द्विशतवर्षप्राचीना अङ्कसिद्धान्तप्रणाली सरलीकृता अस्ति। ज्यामित्याम् अभिनवप्रणालीम् अनुसन्धातुं प्रोफेसर् मञ्जुलभार्गवः प्रतिष्ठाम् आवहति। संस्कृतगणितयोः अन्योन्यसम्बन्धस्य व्याख्यापकेन अमुना सह अचिरमेव मैसूरुनगरे भारतीयविज्ञानपरिषदि सहभागप्रसङ्गे अस्मदीयवार्ताहरेण निखिलसिंहेन सम्भाषितम्। संस्कृतं तु अतिप्रियभाषा। संस्कृतगतानां विशिष्टगणितीयसूत्राणां च अध्यापनम् अधिकृत्य कथं प्रेरणा अधिगता इति विषये प्रोफेसर् भार्गवः प्रावोचत्। Oh, actually, so one of my greatest inspirations when I was growing up was my grandfather, who was a Sanskrit scholar. And so a lot of what I learned about mathematics growing up as a child was through what he taught me about the rhythms of Sanskrit poetry and about the frequencies that are used in music. There's a lot of mathematics there. The Sangeet Ratnakar is a great musical work on which Indian music is based, but it also has a tremendous amount of amazing mathematics in it, describing how to improvise and rhythmically, how to choose frequencies nicely so that they sound good to the ear. And this is all mathematics. And so I got very inspired by these mathematical ideas in music and in ancient Sanskrit works. And that was a big influence on me when I was growing up from my grandfather. विशुद्ध गणितज्ञः सन् भारते गणितस्य इतिहास विकास विषये विज्ञापयता प्रोफेसर् भार्गवेण प्रतिपादितम्। I mean, India has a very rich mathematical history, going back to ancient times as well as in modern times. In ancient times, a lot of algebra was developed here, a lot of combinatorics was developed here, a lot of geometry was developed here in India, going back to ancient times. We often don't learn about that in school because historians of mathematics haven't really brought it out in India as much as they have in the West. We learn more about Indian mathematics in the West than we do in India sometimes. And I think it'd be nice to bring that out. It's nice to know what the true history is, and it's also nice for young people to get inspired by things that happened on this soil. But also in modern times, India has made great contributions to mathematics. Ramanujan is actually one of the greatest heroes for me. प्रिन्स्टन् विश्वविद्यालये गणितीय सूत्राणाम् अध्यापन प्रणालीं विशदीकुर्वता तेन सूचितम्। One of my favorite sutras from ancient Sanskrit is a word called Yamata Rajabhana Salagam. It's the first example in history of what's called a De Broglie sequence, and it was used in ancient India to preserve rhythmic compositions for posterities. So they used this word to make an error correcting code. And so it's the first example in history of an error correcting code. And so I use this example in my class to illustrate what an error correcting code is, and also give it as the first example in history where it was used. And it's a very beautiful one because it originates in poetry. It takes a long time. Obviously, I didn't explain it in great detail here. It takes an hour or two to explain that whole process of how they use this sutra, this short sutra. There's a rhythm called Shardula Vikridatam, which is a 19-syllable meter. The composer wanted to make sure that this is preserved forever. So what he did is he wrote a poem about this meter, in the meter, because it's very easy when you pass down a meter from generation to generation, a rhythm, somebody might change the rhythm a little bit. These ancient poets didn't want anything changed. So they made a poem about the meter, in the meter, with a description of the meter. I can tell you the poem. It goes, Suryashvai adima sajo satatgah shardula vikriditam. And that translates into, if there are 12 plus 7 syllables in the form ma saja satataga, which is the rhythm, that's a code for the rhythm, then it's called the play of the tiger. So another one of my favorites that I always like to lecture about is the gait of the cobra. Bhujanga prayatam chaturbhiryakarei. And that's a shorter one. And many, many poems have been written in that meter as well. And that meter also, for the same reason, has been preserved for thousands of years because of this mathematical error correcting code that's embedded in it. गता मे भीतिः मुदितास्मि अहम्। मह्यं तु पुस्तकवाचनमेव बहु रोचते। पुस्तकानां सङ्ग्राहकः अस्मि। त्वादृशाम् एव दिल्ल्यां सम्प्रति विश्वपुस्तकमेलनम् आयोज्यते। अद्यतने सरलशिक्षणक्रमे अयमेव विषयः। नमस्कार, स्वागत है आप सबका। कुछ न कुछ नया जानने की लालसा बच्चे हो या बूढ़े सभी में हमेशा रहती है।
ज्ञान प्राप्ति के यूं तो इंटरनेट जैसे तीव्र और व्यापक माध्यम आजकल उपलब्ध हैं, किंतु फिर भी टेक्नोलॉजी के इस आधुनिक युग में पुस्तकों के प्रति प्रेम और उनका महत्व कतई कम नहीं हुआ है। हर वर्ष लगने वाले विश्व पुस्तक मेले से यह बात भली भांति साबित होती है। 9 जनवरी से 17 जनवरी तक चलने वाले इस विश्व पुस्तक मेले के बारे में आज हम बात करेंगे अपने संस्कृत शिक्षण के इस आज के नए अंक में। हम अपने पहले वाक्य से शुरू करते हैं। विश्व पुस्तक मेलकम दिल्ल्यां प्रतिवर्षम आयोज्यते। विश्व पुस्तक मेलकम दिल्ल्यां प्रतिवर्षम आयोज्यते। इस विश्व पुस्तक मेले में भारत ही नहीं अपितु विश्व भर की पुस्तकें उपलब्ध हैं, जिनसे हमें उन देशों की सभ्यता और संस्कृति के बारे में जानकारी प्राप्त होती है। अब है हमारा दूसरा वाक्य। एतद् मेलकम एशिया क्षेत्रे बृहत्तमं कथ्यते। एतद् मेलकम एशिया क्षेत्रे बृहत्तमं कथ्यते। बृहत्तमम अर्थात सबसे बड़ा। एशिया का यह सबसे बड़ा विश्व पुस्तक मेला कहा जाता है। हमारा तीसरा वाक्य है। प्रायः 40 वर्षेभ्यः इदं मेलकम आयोज्यते। प्रायः 40 वर्षेभ्यः इदं मेलकम आयोज्यते। 40 अर्थात 40 वर्षों से भी ज़्यादा समय से यह मेला आयोजित किया जाता है। अब है हमारा चौथा वाक्य। मुद्रित पुस्तकानि अतिरिच्य मेलकेऽस्मिन् दृश्य श्रव्य पुस्तक पट्टिकाः अपि उपलभ्यन्ते। मुद्रित पुस्तकानि अतिरिच्य मेलकेऽस्मिन् दृश्य श्रव्य पुस्तक पट्टिकाः अपि उपलभ्यन्ते। मुद्रित पुस्तकानि अर्थात छपी हुई पुस्तकें, अतिरिच्य अर्थात अतिरिक्त, दृश्य श्रव्य पुस्तक पट्टिका अर्थात ऑडियो वीडियो सीडीज। संस्कृत में सीडीज को सांद्र मुद्रिका भी कहा जाता है। तो इस बार जब आप इस मेले में जाएं तो संस्कृत शिक्षण की भी पुस्तकें अपने साथ लाएं और साथ ही वार्तावली भी देखते रहें। मुझे अनुमति दें, अगले सप्ताह फिर मिलेंगे किसी नए विषय के साथ। तब तक के लिए नमोस्तु, शुभम भवतु। ऋचे सुभाषितगतः विद्या विषयस्तु बहुचर्चितः आयुर्वर्धनाय मनोरञ्जनमपि नितान्तम् आवश्यकं। तर्हि वार्तावल्यां किमपि मनोरञ्जकं स्यात्। मनोरञ्जकस्तु परिधिप्रभाकः। न हि विस्मर्तव्यं वार्तावलीयं स्पर्धागीतं। न विस्मरामि। अद्य तु निर्णयघोषणादिवसः। स्पर्धागीतमासीत् मेघाछाये आधिरात्। हर्षविषयोऽयं यत् गीतमिदं संस्कृतेन अनुद्य 38 स्पर्धकैः प्रेषितमस्ति। तत्र चापि कैश्चित् तु अस्य स्वरानुबद्धः अनुवादोऽपि प्रेषितः। संजय, उत्कंठां मे शमय अधुना। स्पर्धा निर्णयं घोषय। मेघाछाये आधिरात् इति गीतस्य गेयतानुकूल मौलिकानुवाद प्रेषकेषु अद्यतन विजेता अस्ति झारखंड राज्ये नेतरहाडस्थलीयः विंध्याचल पाण्डेयः। मेघाच्छन्ने तु निशीथे गतानि द्रावैरिणी। मेघाच्छन्ने तु निशीथे गतानि द्रावैरिणी। कथय करवाणि किं सखि गृहेषु ज्वलन्ति दीपाः दहति मे तोचितम्। वायुर्दशति शूलवत्तु अंशुकेनाकृष्टम्। पतन्ति नेत्राम्बूनि गतानि द्रावैरिणी। कथय करवाणि किं मेघाच्छन्ने तु
तु निशीथे गतानि द्रावरिणी मी तुरुष्टः सकल स्वप्नः भग्ना खलु मे आशा अर्क्षभ्यां गंगा प्रवहति तदपि चित्ते तृषा मनसि जं कथयानिकं गतानि द्रावरिणी कथय करवाणि किं मेघाच्छन्ने तु निशीथे गतानि द्रावरिणी भूयो भूयः अभिनन्दनानि भवते। संजय, जानासि गीतमिदं पञ्चमकक्षायाम् अधियानेन बालेन गीतमस्ति। जानामि। सममेव अमुना गीतेन सम्बद्धम् अन्यत् अपि वैशिष्ट्यम् एकं वर्तते। अस्मिन् मूलगीते चुनरिया इति शब्दः प्रयुक्तोऽस्ति। तत्कृते स्पर्धकैः नानाविध मनोरम शब्दाः प्रयुक्ताः। के सन्ति ते? ते सन्ति दुकूलम्, उपांशुकम्, उत्तरीयम्, अवगुण्ठनम् इत्येते। अस्तु, अयमेव क्रमः अग्रेपि प्रवर्तेत इत्येव कामयामो वयम्। विजेत्रीवर, भवते तु चाय कॉफी पानार्थं पात्रमिदम् उपायनीक्रियते। सम्प्रति च अभिनवं स्पर्धागीतम्। इदमस्ति लक्ष्य चलचित्रस्य कंधों से मिलते हैं कंधे, कदमों से कदम मिलते हैं, हम चलते हैं जब ऐसे तो दिल दुश्मन के हिलते हैं। कंधों से मिलते हैं कंधे, कदमों से कदम मिलते हैं, हम चलते हैं जब ऐसे तो दिल दुश्मन के अस्य गीतस्य गेयतानुकूल मौलिकानुवादः जनवरी मासस्य 18 दिनं यावत् प्रेषणीयः। स्पर्धा निर्णयश्च तदनु 23 दिनाङ्के घोषयिष्यते। दर्शकानां पत्रोल्लेखः वार्तावल्याः अभिन्नाङ्गं वर्तते। प्रतिसप्ताहम् इव अयमपि सप्ताहः भवतां प्रोत्साहन प्रतिक्रियाभिः मोदकरः सिद्धः। शगुन सिन्हा लिखति यत् वार्तावली जनेभ्यः रोचते इति तथ्यं तु सर्वैः ज्ञायते। मह्यमपि प्रतिसप्ताहीयं प्रसारणमिदम् अतीव रोचते। डॉक्टर संजीत कुमार झाः ब्रूते यत् शनिवासरः नूनमेव विशिष्टः खलु मह्यं, यतः दिनेऽस्मिन् वार्तावली मोदयति मम चेतांसि। डॉक्टर अरविंद तिवारी लिखति दृष्ट्वा वार्तावलीम् अद्य नृत्यतीव मनो मम, दृष्ट्वा मेघं यथा मुग्धो मयूरो नृत्यति प्रियः। शेष शिवाशैलं वदति यत् वार्तावल्याः नियमितदर्शकोऽहं। वार्ताप्रसारणक्रमे तु भवता विविध संस्थासु समायोज्यमान संस्कृतकार्यक्रमाणाम् अपि वृत्ताङ्कनं क्रियते, तच्च मोदप्रदम्। आयत्यामपि भवतां स्नेहसिक्तपत्राणि अस्मान् सम्प्रेरयेयुः। तदर्थं च अस्मदीया सङ्केतावलिः अस्ति ddnewsforsanskrit@gmail.com। ट्विटर, फेसबुक माध्यमाभ्यामपि सम्पर्कः शक्यः। तदर्थं च सङ्केतसूत्रमस्ति। तर्हि भवताम् उद्बोधकप्रतिक्रियाभ्यः प्रतीक्षमाणाः वयं विरमामः अत्रैव अस्मिन् अङ्के। पुनश्च उपस्थास्यामः अभिनवां वार्तावलीम् आदाय आगामिनि शनिवासरे। तावत् क्षेमस्थैर्यमस्तु। नमो नमः। कंधों से मिलते हैं कंधे, कदमों से कदम मिलते हैं, हम चलते हैं जब ऐसे तो दिल दुश्मन के हिलते हैं। अब तो हमें आगे बढ़ते हैं रहना, अब तो हमें साथी है बस इतना ही कहना। अब तो हमें आगे बढ़ते हैं रहना, अब तो हमें साथी है बस इतना ही कहना। अब जो भी हो शोला बन के पत्थर है पिघलाना, अब जो भी हो बादल बन के पर्वत पर है छाना। कंधों से मिलते हैं कंधे, कदमों से कदम मिलते हैं, हम चलते हैं जब ऐसे तो दिल दुश्मन के हिलते हैं। कंधों से मिलते हैं कंधे, कदमों से कदम मिलते हैं, हम चलते हैं जब ऐसे तो दिल दुश्मन के हिलते हैं।